जनाः शिवोतमरसुः तस्यो भाजयति हनाः तस्यो तरिवमातराः तत्स्मारङ्गो आपयनाः यथाचनाः ओम पवित्रो पवित्रं सर्वो पापः गतविभोः जेस्मरे पुण्डरीकाक्षो सर्वायुभ्यन्तरोः सुदेः पापहं पापकर्माणि पापात्मा पापसम्भवाः त्राहि मां पुण्डरीकाक्षो। ଏବେ ନାହିଁ, ଏବେ ନାହିଁ। କାନ୍ଦିଲେ କାନ୍ଦ। ପୂଜା ହେଇଗଲେ ଏଇଟା ଆଗ, ଆଉ କୁଆଡ଼େ ମିଳିବ? ହେଲା ପବନ ବାଇଆ କରିବି। ସୋଚରେ ଏଇଟା ନାହିଁ, ଏଇଟା କରବେ ନା। ବୁଲି ବୁଲି କରୁ ହେଲା। ରିଙ୍ଗ ହଉଥିଲା କିନ୍ତୁ ଭାଇନା, ମୋ ଭିତରେ ଅଛି ମୋବାଇଲଟା, ରିଙ୍ଗ ହଉଥିଲା ଖାଲି ଖାଲି, ମୁଁ ଦେଖିନି ଏଇଟା ମୋବାଇଲ। ଏଇଟା ଖାଲି ହେଲା। ଲାଗିବ ତ ମନ ସେଇଟା ଏକା ତ। ସେ ଭୋଗ ନେଲାଣି ପରା ଭାଇନା, ନେଲାଣି, ସିଏ ନେଇକି ଦେଲାଣି। ଖାଉ ଥାଉ ଥାଉ, ନେଇ ଦେଲାଣି। ହଁ, ନେଇ ଦେଖ, ନହେଲେ ତମର ବି ଟିକେ ନେଇ। ଅଛୁ ଏତେ ଲୋକ। ॐ वटवन्द्रैस्यो ब्रह्मारुषिः देवेः गायत्री छन्दो वटोर्देवता वटुग्रहणी दुर्गा। नमस्कारः। अथ श्रीकुसुमं श्यामं पद्माक्षो पितवाससम् कदम्बो मालिनं कृष्णो ध्यायते। ॐ विघ्नतरणी विघ्नटवे हव्यवाणो विघ्न व्याळकुलो विमान गरुडो विघ्नेवो पञ्जाननः विघ्न तुङ्गगिरि प्रभेदरपवे विघ्नं बुधेर्वाढवे विघ्ना गौगगनः प्रचण्डपवन विघ्नेश्वरो पातुनः। ॐ सर्वो विघ्नविनाशायो सर्वमङ्गलहेतवे पार्वती प्रियपुत्रायो गणेशायो नमः। वक्रतुण्डो महाकायो सूर्यकोटे समप्रभो निर्विघ्नं कुरु मे देवो सर्वकार्येषु सर्वदा। ॐ श्रीरामं त्रिनेत्रं तदतरजठरं हस्ते पद्मे दधानं दन्तपाशङ्कुशेषानं ବଜରଙ୍ଗୀ। बीजपुराविरामं बालेन्दु दैत्यमौलिकरपितवसनं दानपुराद्रगण्डं भोगिन्द्राबद्धमौली भजन गणपति এই ইয়ার দে। रक्तवस्त्राङ्गरागम् এই ইয়ার দে না। চণ্ডী এই ইয়ার দে, ইয়ার দে। जाधुम्राख्यगोचण्डमुण्डवधिने जारक्तोः विदासिनि शक्ति शुम्भनि शुम्भदैतदलिनि जसखे लक्ष्मीपरा सा देवी नवकटिमूर्ति सहिता पातु मां विश्वेश्वरी। जगदानन्दकन्दायो प्रणतार्थे हराय च निरन्तर निवासाय जगन्नाथाय ते नमः। ॐ श्रीगणपत्या दुर्गमाधवाभ्यं नमो नमः। ॐ अम्बे अम्बिके अम्बालिके नमानयते कश्चन स्वस्त्यस्यो सुखो सुभद्रेकं काम्पिल्यं वासिनीं। ॐ श्रीमहायन्त्रायो नमो नमः। ॐ तिष्ठो पुरुषं। ॐ विष्णु पृथिव्यं स्वदेशे संवस्थिता तदे सख्यो वसख्यो। ॐ दं तर्हि भगवती समहि स्वाहा। संवस्थिता धरे संयोम संयो ओम गं धरित्री भगवती समये स्वाहा ओम तिष्ठो पुरुषिं सोमे सेभमे संवस्थिता धरे संयोम संयो ओम गं धरित्री भगवती समये स्वाहा ओम दीपधारायु नमः दीपधारायु वाहयामि दीपधारायु अत्र गच्छो यः गच्छो यः तिष्ठो अत्र अधिष्ठानं पूजाग्रहणम् आवाहनं संस्थापनं सन्निधानं सकलीकरणं भीमुद्रायं हृदीकरणमहामुद्राय सर्वकरणानि आसनं नमः ॐ दीपधाराय सदेः पादासनं समर्पयामि गङ्गा सरस्वती देव पयोषे नर्मदा जले स्नापयोषि मया देवो ॐ दीपधाराय सदेः नाही टमाटर ॐ दीपधाराय सदेः घृतेन स्नापयामि स्वाहा क्लेशिनीं ईश्वरी सर्वभूतानां रामहं बहिश्रम् ॐ दीपधारायुनानावन्नानि घृतानि नानागन्धोजुतानि च नानावन्नानि पुष्पाणि शोभार्थं प्रतिगृह्यतं दीपधारायुपुष्पाणि सदाः वनस्पतीरसदिव्यूहा गन्धासुवनहर अग्निहो सर्वदेवानं रूपयं धूपं स्वाहा दीपं नमः धूपदिवार्धे पुष्पं नमः ततो नमस्कारः भवदीपो दीपरूपस्त्वं कर्मशाखे अविघ्नं कुरु यावत् पूजा समाचरेत् तावतो स्वस्तिराभवः दीपं जाते परं ब्रह्म दीपं जाते जनार्दन दीपं जाते हरित् पापो एष दीपो नमः ॐ आसन ॐ अप सर्वं जीभूता जीभूता भूमिसंस्थिता जीभूता विघ्नकर्ता रस्तिरस्यन्दोः शिवागयाः ॐ आसनमन्त्रस्योः निर्वृत्तदोषेः छन्दाः सन्देवता अनन्ददीपं ॐ पृथिवीतया धृतलोकाः देवे त्वं विष्णुनं धृता पञ्चधाराय मङ्गेभूः पवित्रोः आसनं गुरुः ॐ अधरशक्तिः कमलासनाय नमः ॐ भामे गुरुभ्यो नमः परं गुरुपरापरपरमेष्ठे गणपतये नमः मध्ये गणधारणरुद्रेयम्बिके भास्कर नमः पृष्ठे क्षत्रबालाय नमः अग्रे दुर्गाय नमः नमः ॐ रवीन्द्राय नमः रङ्गग्रय नमः सङ्गमाय नमः मङ्गवरुणाय नमः कुम्भराय नमः ऊर्ध्वैवङ्गमन्दाय नमः तदूः नमः निर्धरं स्वाहा ॐ ओमयुमारम्भकरमं शुभं भवतु अयुमारम्भकरमं शुभं भवतु युमारम्भकरमं शुभं भवतु सर्वो मङ्गलमङ्गल्ये वरणी वरदोः स्वं नारायण नमस्कृत्यं सर्वकर्माणि आभिकृतार्थसिद्ध्यर्थो पूजेतु सर्वो नमः ॐ वरुणस्योः स्तम्भनमसि वरुणस्योः स्कम्भः सजनिस्तु वरुणस्युरुत्सदनवासि वरुणस्युरुत्सदनवासिदा एते कुम्भे वरुणाः स्थापयामि तदोह नमस्कारः ॐ गणनन्त्वा गणपतिं हवामहे प्रियनन्त्वा प्रियपतिं हवामहे निधिनन्त्वा निधिपतिं हवामहे भोसो मम ॐ गणपतये नमः गणपतिमावाहयामि गणपतये अत्रागच्छुः ॐ वरुणाय नमः वरुणमावाहयामि श्रीवरुणाय अत्रागच्छु ॐ आदित्यानुरिभ्यो नमः आदित्यान्नवग्राहनावाहयामि अत्रागच्छुः ॐ इन्द्रादश्रीपालिभ्यो नमः इन्द्रादेवस्तिपालाहनावाहयामि इन्द्रास्तिपालाहत्रागच्छो ॐ ग्रामदेवतायै नमः ग्रामदेवतामावाहयामि ग्रामदेवतायै अत्रागच्छो ॐ श्रीष्टदेवतायै नमः श्रीष्टदेवतामावाहयामि श्रीष्टदेवतायै अत्रागच्छो ॐ यः गच्छो यः तिष्ठो अत्राधीष्ठानं निर्माणं पूजाग्रहणम् आवाहनं संस्थापनं सन्निधानं।